नमस्कारः मित्राणि। अद्य अहम् एकां कथां श्रावयामि। लोके बहवः जनाः सन्ति। तेषु केचन चिन्तयन्ति मम समीपे धनं नास्ति, स्वर्णाभरणानि न सन्ति, अहं धनरहितः, दारिद्र्यम् अनुभवामि, एवं चिन्तयति। परन्तु अस्माकं समीपे महती सम्पदस्ति, जानन्ति वा? कश्चन दीनमुखः मार्गे आगत्य एकत्र स्थितवान्। तं दृष्ट्वा गोपालः इति कश्चनः पृष्टवान्, हे अनुजा, का भवतः स्थितिः? भवान् कष्टेषु अस्ति वा इति पृष्टवान्। सः उक्तवान्, सत्यं, दारिद्र्यनामके कष्टे अस्मि इति। भवान् असत्यं वदति इति गोपालः उक्तवान्। अहम् असत्यं न वदामि, मम स्थितिं पश्यतु इति सः दीनः उक्तवान्। भवतु भवतु, भवतः दारिद्र्यम् अहं नाशयामि। भवान् एकं कर्णं कर्तयित्वा ददातु, 1,000 रूप्यकाणि ददामि अहम् इति गोपालः उक्तवान्। निर्धनः नाम धनरहितः चकितः अभवत्, आश्चर्यम् अनुभूतवान्। मम कर्णं वा न ददामि इति उक्तवान्। अस्तु, एकं नयनं यच्छतु, अहं 2,000 रूप्यकाणि यच्छामि इति गोपालः उक्तवान्। नयनं वा? नास्ति नास्ति, अहं न यच्छामि इति तिरस्कृतवान् निर्धनः। अस्तु, 5,000 रूप्यकाणि यच्छामि, एकं करं ददातु इति पुनः गोपालः उक्तवान्। निर्धनः न अङ्गीकृतवान्। एवं मूल्यं वर्धयन् एकैकम् अवयवं पृष्टवान् गोपालः। निर्धनः एकमपि न अङ्गीकृतवान्। पार्श्वे स्थितः सुभाषः इति कश्चनः सर्वं श्रुतवान्। श्रुत्वा उच्चैः हसितवान्। निर्धनः कोपेन पृष्टवान्, किमर्थं हसति? मम दारिद्र्यं दृष्ट्वा भवान् हसतिवान् वा इति। सुभाषः उक्तवान्, हे अमायका, भवान् न अवगतवान् वा? भवान् निर्धनः नास्ति, भवतः शरीरस्य अवयवानां मूल्यं पश्यतु। एतस्याः अवयवसम्पदः सद्विनियोगं करोति चेत् भवतः दारिद्र्यमेव नश्यति। कथमित्युक्ते, आलस्येन मा भवतु, समयं नष्टं मा करोतु, श्रमं कृत्वा सुखेन आरोग्येन च जीवतु इति उक्तवान्। एतैः वाक्यैः सः निर्धनः स्फूर्तिं प्राप्तवान्, कार्यार्थं गतवान्। अतः अस्माभिः किं करणीयम् इत्युक्ते, वृथा समययापनं न कृत्वा समयस्य सदुपयोगं कुर्मः चेत् वयं सफलतां प्राप्नुमः, एवं च सुखेन जीवितुं शक्नुमः। अनेन अस्माकं दारिद्र्यमेव न भवति। अस्तु वा? कथा सम्यक् अस्ति खलु? धन्यवादः।